प्रायः पूर्व संदर्भम उक्त्वा अग्रे चलिष्यामः। इतः प्राक् चर्चा आसीत् यद् द्वन्द्वे कृते सति यदि अर्थः क्रियते चेत् तदा पन्थानुपन्थानः इत्यादौ समासान्तस्य आपत्तिः करौ कराः इत्यत्र एकवद्भावस्य आपत्तिः। अतः द्वन्द्वे प्रसक्ते एकशेषः इति अस्माभिः अंगीकार्यः इति एतत् प्रकरणं पूर्वतः प्रचलन् आसीदिति। इदानीं मूले पश्यामः। यत्तु प्राचा मूले द्रष्टव्यं, तस्य व्याख्या अस्माभिः करिष्यते। यत्तु प्राचा राम राम औ इति स्थिते इत्युक्तम् एक विभक्तौ परत इति च तत्र इत्थम् उक्ति संभवः राम राम इत्यत्र अवयवोरिव समुदायस्यापि प्रातिपदिक संज्ञा अस्ति मिलितेन अर्थवत्वात् इति एकः प्रसङ्गः अस्ति। सिद्धान्तकौमुद्याः मूले राम राम औ अस्यां स्थितौ तत्र वृद्धिरेचि तु सूत्रेण वृद्धि प्राप्यते, परञ्च तस्याः वृद्धेः प्रथमयो पूर्वसवर्णः इत्यस्यापि प्राप्तिरस्ति। यतोहि प्रथमा द्वितीयो अमि अचि परे पूर्वोक्तेकादेशः अस्ति। पुनश्च वदति नहीं अत्र पूर्वरूपः बाध्यते। पूर्वरूपः नादिचि एकं सूत्रम् अस्ति, इति च परे पूर्वसवर्णदीर्घो न भवति इति। अतः यः पूर्वसवर्णः अत्र वृद्धिं प्रबाध्य प्रवृत्तः आसीत् तस्य इदानीं नादिचीति सूत्रेण निषेधः कृतः। अतः स पूर्वसवर्णः प्रत्यागतः। पुनश्च वृद्धेरवसरः आगतः। येन बाधितः आसीत् स स्वयं बाधितः। अतः वृद्धिरेचि इत्यस्य अवसरः आगते सति वृद्धिर्भवति। तेन वदति अयि भोः वृद्धेः प्राक् एकशेषः कृतः अस्ति। इदानीं चर्चा क्रियते राम राम औ। अत्र औ इति विभक्तिस्तु अवलोक्यते, परञ्च राम इत्यत्र विभक्ति न अवलोक्यते। अतः विभक्तौ परतः यदि एकशेषः क्रियते चेत् एकत्र विभक्ति अस्ति, अपरत्र विभक्ति नास्ति। यतोहि या पूर्वा विभक्तिरासीत् सा विभक्तिस्तु सुपो धातु प्रातिपदिकयोः इति सूत्रेण तस्याः विभक्तेः लुक् अस्ति इति। तदा अत्र समाधानद्वयं दत्तमस्ति। वदति यदा प्रातिपदिक संज्ञा क्रियते तदा समुदायस्य प्रातिपदिक संज्ञा भवति। यतोहि द्वन्द्व समासे कृते द्वन्द्व समासे प्राप्ते च यदा विभक्तेर् लुक् भवति तदा पुनः कर्तव्यत् समासस्य इति सूत्रेण प्रातिपदिक संज्ञा विधीयते। अप्रातिपदिक संज्ञा समुदायस्य विधीयते। अतः समुदाये तत्र प्रातिपदिक संज्ञा अस्ति। यथा कस्यचिदपि प्रातिपदिकस्य प्रातिपदिक संज्ञा क्रियते तदा प्रत्येकस्य तत्र प्रातिपदिक संज्ञा भवति। अतः यथा प्रातिपदिकत्वम् उभयत्र राम इत्यत्र द्वितीय राम इत्यत्र
यतो हि समासे जाते समुदायस्य प्रातिपदिक संज्ञा कृता अस्ति। समुदाये प्रथमोऽपि भागः समुदाये द्वितीयोऽपि भागः अस्ति। अतः द्वयोः अपि घटिकीभूतयोः समुदायस्य प्रातिपदिक संज्ञा अस्ति। तदा लिखति राम राम औ इति स्थिते इत्युक्तं मूले एकविभक्तौ परतः। एक विभक्तौ परतः इत्यत्र औ विभक्तौ परतः उभौ रामपदौ पदे उभे रामपदे समाने एव वर्तेते एक से कृता। तत्र इत्थम् इत्थम् उक्ति संभव राम राम इत्यत्र अवयवोरिव समुदायस्यापि प्रातिपदिक संज्ञा अस्ति। यथा एकस्य अवयवस्य सुविभक्तौ सत्यां प्रातिपदिक संज्ञा आसीत्, द्वितीयस्यापि राम इत्यस्य सुविभक्तौ सत्यां प्रातिपदिक संज्ञा आसीत्, तथैव इदानीं सोर्लुकि जाते समुदायस्य राम राम औ इति एतत् समुदायस्य प्रातिपदिक संज्ञा अस्त्येव। मिलितेन अर्थवत्वात् यतो हि इदानीं समासः कृतः अस्ति मिलिता अस्ति, अतः मिलितेन अर्थवान् अस्ति इति। अतएव तत्र स्वार्थ विषये जहत् स्वार्थावृत्ति अजहत् स्वार्थावृत्ति अस्माभिः स्वीक्रियते, एकार्थी भावः स्वीक्रियते, समासे खलु भिन्नैव शक्ति पंकज शब्दवत् इति अस्माभिः अंगीक्रियते। तत्र सामर्थ्यम् अस्ति, सामर्थ्यं द्विधा एकार्थी भावः विवक्षा च। एकार्थी भावः यदि सामर्थ्यम् अस्ति तत् सामर्थ्यं तत्समुदाय घटकेषु सर्वत्र समुदाये यावन्तः घटकाः सन्ति तेषु सर्वेषु घटकेषु तत्सामर्थ्यं भवत्येव। तदेव लिखितम् अस्ति तत्सामर्थ्यात् अर्थवत्वात्, अर्थवत्ता तु उभयत्र तिष्ठति इति। लिखितं मिलितेन अर्थवत्वात्, तत्र पृथक्तया इदानीम् अर्थवत्ता नास्ति। समासात् प्राक् तु पृथक्तया अर्थवत्ता आसीत्, गते समासे पृथक्तया समूहे अर्थवत्ता अस्ति। अतः यदि विशेषणं किमपि आगच्छति चेत् तदा समुदायस्य विशेषणं भविष्यति। तदेव तत्र नियमः अस्ति। किं नियमः अस्ति? यत् समासः कृतः भवेत् तत्र यदि विशेषणं किमपि आगच्छति चेत् तदा समुदायेन भवति। रिद्धस्य राज्ञः पुरुषः एत्यत्र पुरुषस्य अन्वयः सविशेषणानां वृत्तिर्न वृत्तस्य च विशेषणयोगो न अस्ति न वा? तदा राजपुरुषः यदि कृतः अस्ति चेत् तदा रिद्धस्य इति यत् पदं वर्तते तत्र रिद्धस्य पदस्य राजपुरुष घटकीभूतस्य राज्ञ इति पदेन सह यदि अन्वयः क्रियते चेत् अन्वयः भवितुं नार्हति। अतः शोभना राजपुरुषः इति यदि क्रियते चेत् तदा शोभनत्वं यत् प्रकारत्वं तत् राजपुरुष इति समुदायस्य भवितुम् अर्हति। तत्समुदाये अर्थवत्ता भवति समासे सति। यथा एक द्वित्वं कदाचित् क्रियते, द्वित्वं क्रियते चेत् तदा यदि कस्यचित् धातोः समुदायस्य धातु संज्ञा क्रियते तदा तस्मिन् धातौ यावन्तः अवयवाः भवन्ति तेषां सर्वेषां धातु संज्ञा स्वतः एव भवति। यदि वृक्षः क्वचित् प्रचलन् भवति, यदि वृक्षः क्वचित् प्रचलन् भवति तस्य यावन्तः यावत्यः शाखाः भवन्ति ताः सर्वाः अपि शाखाः प्रचलन्त्येव। न्यायः वर्तते वृक्षः प्रचलन् सः वै प्रचलति इति। अतः यत्र यदि समुदायस्य अर्थवत्ता कल्प्यते चेत् तदा तद् घटकीभूता
यावन्तः शब्दाः भवन्ति तत्रापि अर्थवत्ता स्वतः भवत्येव तदेव लिखितमस्ति। एवं मिलितेन अर्थवत्वात् अवगतम्। अकृते समासे प्रत्यवयवं प्रतिघटकम् अर्थवत्ता, कृते समासे च अवयवी अर्थवत्ता न अपितु समुदाये अर्थवत्ता। समुदाये अर्थवत्ता अस्ति चेत् अवयवी अर्थवत्ता अस्ति, परञ्च पृथक्तया अर्थवत्ता न समुदाय निष्ठत्वादेव तत्र अर्थवत्ता अस्ति। न च अर्थवत्वेपि समासग्रहणस्य नियमार्थत्वात् नैवमिति वाच्यं यत्र समुदाये पूर्वो भागः पदं तद विषयको नियम इत्युक्तत्वादिति। यद्यपि कर्तद्धित समासाश्च इति सूत्रं भवद्भिरधिगतमेव पठितमेव तत्र समासग्रहणं नियमार्थम् अस्ति इति। तत्र यतोहि यत्र समासः क्रियते राज्ञा पुरुषः अत्र यदि वयं पश्यामश्चेत् तदा असौ अर्थवान् तु अस्त्येव, परञ्च अर्थवत्वात् प्रातिपदिक संज्ञा प्राप्नोति। परञ्च वदति अयि भो तत्र केवलम् अर्थवत्वमेव नापेक्षितम् अन्यदपि अपेक्षितम् अस्ति। तच्च किं भवेति? धातु भिन्नं पदं कीदृशं स्यात्? धातु भिन्नं। वदति अस्माभिः सर्वेपि धातवः स्मृताः कण्ठीकृताः क्वापि राजनिमस्पुरुषु एतादृशः धातुर्नावलोकितः अतः धातु भिन्नोऽपि वर्तते। वदति अयि भो तत्र अप्रत्ययः अपि वर्तते। चिन्ता मास्तु, मया सर्वेपि प्रत्ययाः अधीताः कण्ठीकृताः क्वापि एतादृशः प्रत्ययः नावलोकितः न च स्मृतः राजनिमस्पुरुषो इति। वदति अयि भो तत्र प्रत्यय शब्दस्य आवृत्तिरस्ति, अकृतस्य आवृत्तस्य तत्र तदन्तलाभेन प्रत्यान्तत्वम् अस्ति। अतः प्रत्यान्तत्वं तु अस्त्येव, यतोहि प्रत्ययः अन्ते यस्य असौ प्रत्यान्तः। इदानीं सु प्रत्ययः अन्ते तिष्ठति अतः प्रत्यान्तः अस्ति। वदति अयि भो प्रत्यान्तत्वमपि तत्र नास्ति, यतोहि प्रत्यान्तत्वं किम् इति परिभाषया ज्ञातव्यम्। यस्मात् प्रत्यये विधिस्तदादि तदन्तस्य ग्रहणं भवति परिभाषा अस्ति। यस्मात् प्रत्ययः विहितः। यदि इदानीं यदि राजनस्पुरुषु इत्यत्र सु प्रत्ययः गृह्यते चेत् तदा सु प्रत्ययः कस्मात् गृहीतः? पुरुषपदात् अस्ति न वा? परञ्च स पुरुषपदम् आदौ न तिष्ठति। आदिर्नां परस्मिन् सति यस्मात् पूर्वो नास्ति स आदिः। इदानीं तु तस्मात् पूर्वः न प्रत्ययः तस्मादपि पूर्वः तत् राजन् प्रत्ययः अतः प्रत्यान्तत्वं नास्ति। वदति अयि भो प्रत्यान्तत्वं नास्ति, प्रत्ययत्वं नास्ति, धातुत्वं नास्ति, अर्थवत्वम् अस्त्येव। तदा पूर्वेणैव सूत्रेण प्रातिपदिक संज्ञा स्यादिति। अवगतम्? पुनः समासग्रहणं नियमार्थम्। अतः नियमं करोति यत्र पूर्वो भागः पदं तस्य चेत् भवति तर्हि समासस्यैव। पूर्व भागो पदमिति दत्तम्। पदमिति पदेन सुप्तिङन्तं पदं यदि गृह्यते चेत् बहुत्र तु भवितुमर्हति, परञ्च बहुपटवा इत्यादि स्थलेषु तत्र भवितुं नार्हति। अतः उक्तं स्वातन्त्र्येण प्रयोगार्ह इत्यपि पदत्वेन ग्रहीतुं शक्यते। यतम् अतः सुबन्तं मास्तु तत्र स्वातन्त्र्येण प्रयोगार्हता यदि अस्ति चेत् अतएव वृषण वस्तु इत्यादि स्वपि गृहीतम् अस्ति। तदेव इत्यादि लिखितम् अस्ति। यथा तत्र समासस्य समासग्रहणस्य नियमार्थत्वे पूर्वो भागः पदम्। तत्पदम् इत्यत्र न केवलं सुप्तिङन्तं पदं स्वातन्त्र्येण प्रयोगार्ह
पदम अपि स्वीक्रियते चेत् तदेव यत्र समुदाये पूर्वो भाग पदम तद विषयको नित्य पूर्वो भाग पदम तत्रैव भविष्यति अतः चेत् भवति यदि समासस्यैव तेन किं व्यावृत्तिर्भवति वाक्यस्य न वाक्यस्य न भविष्यति इति इत्युक्तत्वात् बहुपटवः इत्यादनुरोधेन नियमस्य सजाति विषयतायाः औचित्यात् नियमस्य सजाति ये नियमः यथा यत्र स्वीक्रियते तथा यत्र यत्र संगच्छते तत्र तत्र गच्छेत् एवं न एकत्र तु स नियमः गच्छेत् अतत् सदृशे अन्यत्र तस्य नियमस्य प्रकृतिर् न भवेदिति यत्र तत्र स्वातन्त्र्येण प्रयोगार्थं स्वीकृतं तथैव इहापि राम राम औ इत्यत्र निर्विभक्तिकत्वेपि राम पूर्वस्मिन् स्वातन्त्र्येण प्रयोगार्थता तु अस्त्येव स्वातन्त्र्येण प्रयोगार्थता तु अस्त्येव सु नास्ति तथापि राम इत्यनेन बोधस्तु जायत एव तदा नियमस्य साजातित्वम् अस्ति यथा तत्र गृह्यते तत्र यापि गृह्यतां न सजातीय विषयताया औचित्या च तथा च एकाच दुर्वचन न्यायेन समुदाय प्रातिपदिकादेव दुर्वचनादुत्पत्ति यद्यपि अस्य प्रसंगस्य अत्र औचित्यं नास्ति तथापि दृष्टांत द्वारेण औचित्यं साध्यते वदति कथमिति भू धातुः वर्तते लिट् लकारे यदा प्रथम पुरुषस्य एकवचने तिप् विभक्ति क्रियते भू तिप् इति तिपस्थाने कः आदेशः णलादेशस्य सम्यक् णलादेशे कृते अवशिष्यते तेन भू अ इति सम्यक् अस्ति अत्र द्वित्वं द्वित्वात् प्राक् भुगागमः भुवो लुङ्लिटो अचित्य दुर्वचने चि इति सूत्रात् अचित्यस्य अनुवृत्तिर्भवति अतः अजादि प्रत्यये परे द्वित्वं प्राप्नोति तदा द्वित्वं प्राप्नोति वदति नहीं भुगागमः प्राप्नोति अचि वर्तते भुगागमः क्रियते तदा किं भवति भूप् सम्यक् अस्ति इति धातुरनभ्यासस्य इति सूत्रेण अत्र द्वित्वं क्रियते सम्यक् अस्ति द्वित्वं क्रियते चेत् तदा वदति अयि भोः अत्र अन्यस्यापि सूत्रस्य अधिकारः वर्तते एकस्तु अस्ति एकाचो द्वे प्रथमस्य एकम् अस्ति अजादेर्द्वितीयस्य अस्ति न वा एतद्द्वयं सूत्रम् अस्मान् वदति अयि भोः यदा द्वित्वस्य प्रसक्तिः स्यात् तदा त्वया एतद् ध्यातव्यं स धातुः अजादि हलादर् वा यदि स धातुः अजादि स्यात् तदा द्वितीयस्य एकाचः द्वित्वम् अपेक्षितम् यदि धातुः हलादि स्यात् तथा प्रथमस्य एकाचः द्वित्वं प्राप्नोत् एतद् ध्यातव्यं सा एवं न कर्तव्यं यद् द्वित्वस्य अवसरः अस्ति चेत् द्वित्वं भवेदिति द्वित्वकरणे विचारः आवश्यकः अस्ति स च धातुः अजादिर्हलादिर्वा इति इदानीं भू धातुर्वा अजादि अस्ति हलादिर्वा हलादि अस्ति तदा कस्य द्वित्वं प्राप्नोति आदे एकाच तत्र अजादेर्द्वितीयस्य अयम् अजादिर्नास्ति हलादि अस्ति अतः प्रथमस्य एकाचः द्वित्वं प्राप्नोति सम्यक् अस्ति वदति एकाचः कस्य धातोः यतो धातोः इत्यस्य अधिकारः अस्ति एकाचः कस्य धातोः तो धातु संज्ञा कस्य जाता अस्ति भू इत्यस्य वदति अयि भो भू इत्यस्य धातु संज्ञा जाता अस्ति
परंच अत्र तु भू आनुपूर्वी नास्ति, अत्र तु भूव वर्तते। यादृशः धातु धातु पाठे पारिणा प्रोक्तस्तादृश अयं नास्ति, तद्भिन्नः एव अस्ति। कथम् अस्माभिः ज्ञायते भू धातुरिति? वदति अयो आगमः अस्ति। यदागमास्तद्गुणीभूता तद्ग्रहणेन गृह्यन्ते। लोकेऽपि दृश्यते देवदत्तस्य अंगादिक्ये तद्विशिष्टस्यैव देवदत्तस्य ग्रहणात्। देवदत्तः आसीत्, स मत्सकाशम् आगच्छन् आसीत्। अंधकारे तेन न दृष्टा, विद्युत स्तंभे तस्य शिरः जाता, लग्ना जाता, तेन स्फोटकः जाता। तदा स देवदत्तः नास्ति इति न वार्यते अस्माभिः। देवदत्तस्य अंगादिक्य तद्विशिष्टस्यैव देवदत्तस्य ग्रहणेन यथा ग्रहणं भवति तथैव आगमः अस्ति, अतः धातुरेव अस्ति। अतः यथा भू इत्यस्य धातु संज्ञा कृता अस्ति तथैव आगम समभिप्राय तस्यापि भू इत्यस्य धातु संज्ञा अस्ति। इदानीम् अस्माभिः उपनेत्रेण दृश्यते द्रक्ष्यते वा? अत्र एकाचः कः इति, तत्र प्रथमा एकाचः कः इति। तदा वदति अय्वो एकाचः भू एकाचः अस्ति, ऊ एकाचः अस्ति, ऊब एकाचः अस्ति, भू एकाचः अस्ति। चत्वारः एकाचः अत्र सन्ति, अस्ति न वा? चत्वारः एकाचः। तो यदि चतुर्षु एकाक्षु धातुत्वम् अस्ति न वा? अतः क्वचित् एकस्यैव अंशस्य द्वित्वं क्रियते, तत्रापि धातुत्वं प्राप्नोति। इदानीं दृष्टान्तः दीयते। तो यथा च धातुत्वं चतुर्षु एकाक्षु विद्यमान भवत्येव, कस्यचिदपि द्वित्वं क्रियते चेत् धातोरेव द्वित्वं भवति। तथैव राम राम औ इत्यत्र यदि समुदायस्य प्रातिपदिक संज्ञा कृता अस्ति चेत् तदा तद् घटकीभूतस्य प्रत्येकस्य तत्र प्रातिपदिक संज्ञा अस्त्येव। तदेव दत्तं। तथा च एकाच दुर्वचन न्यायेन यन धातुत्वं सर्वेषु एकाक्षु भवति, अतः धातोस्य यदि द्वित्वं क्रियते चेत् तदा धात्वे विद्यमानं यद्यत् एकाच वर्तते सर्वत्र द्वित्वं प्राप्नोति। परञ्च नियमवशात् क्वचित् आदेः एव एकाचा द्वित्वं, क्वचित् च द्वितीयस्य एकाचा द्वित्वं क्रियते। भवति न वा? परञ्च नाम धातु यथेष्टं नाम धातुषु एकं वार्तिकम् अस्ति। यदि नाम धातु वर्तते तदा यथेष्टं यस्य कस्यचिदपि एकाचः द्वित्वं कर्तुं शक्नोति। नाम यथेष्टं नाम धातुषु। पुत्रम् इच्छति, अत्र पुत्रम् इच्छति इत्यत्र यदि क्यच क्रियते चेत् पुत्रीय भवति। अत्र द्वित्वं प्राप्नोति नाम धातु अस्ति, तो पू इत्यस्यापि एकाचः द्वित्वं भवितुम् अर्हति, त्रि इत्यस्यापि एकाचः द्वित्वं भवितुम् अर्हति, अय्य इत्यत्रापि एकाचः द्वित्वं भवितुम् अर्हति। अतः एव तत्र रूपत्रयं भविष्यति, अनन्तरं कदाचित् वक्ष्यामि। अभिप्रायः अस्ति समुदायस्य धातु संज्ञा कृता अस्ति चेत् समुदाय घटकीभूतस्य प्रत्येकम् एकाच तत्र द्वित्वं प्राप्नोति। तथैव समासः यदि कृतः अस्ति चेत् समुदायस्य यदि प्रातिपदिक संज्ञा भवति चेत् तदा तद् घटकीभूतस्य प्रत्येकं तत्र प्रातिपदिक संज्ञा भवत्येव। तावतापि अर्थ अवयवार्थानां संख्यान्वयेन अनुग्रह संभवात्। अतएव यदि समासः क्रियते इतरेतर द्वन्द्वः क्रियते तदा अस्माभिः संख्यानुगुणं तत्र वचनं क्रियते। यदि संख्या द्वयम् अस्ति द्विवचनं, यदि संख्या बहुत्वं क्रियते चेत् तदा बहुवचनम्। अत्र यतो इतरेतर द्वन्द्वे उद्भूतावयवः स्वीक्रियते, अवयवः उद्भूतः अस्ति यदि द्विकं तदा द्विवचनम्, अवयवः यदि त्रिकम् अस्ति चेत् तदा बहुवचनं क्रियते इति। तावतापि अर्थवतानां संख्यान्वयेन
अनुग्रह संभवात्, अतः तत्र अवयवस्य उद्भूत संख्या दृष्ट्या तत्र संख्या अस्माभिः क्रियते। इदानीम् अत्र शब्दरत्ने पश्यामश्चेत् एतत् पूर्वभागस्य विभक्त्युत्पत्तिम् अनपेक्ष्यैव स्वातन्त्र्येण प्रयोगानर्हत्वात् प्रयोग अनर्हत्वात् इति उच्यते। अस्ति न वा? वदति अत्र तु विभक्ति आसीदेव, विभक्तेर्लुक् कृतः अस्ति, अतः स्वातन्त्र्येण प्रयोगार्हत्वं यद् भवता उच्यते तन्नास्ति। यत्र क्वापि विभक्ति पूर्वतः न दृश्यते न च कृता, परञ्च शब्दः दृश्यते, तेन शब्दः बुध्यते, अर्थः बुध्यते, अतः तत्र स्वातन्त्र्येण प्रयोगार्हत्वं भवद्भिर्ज्ञेयम्। यत्र च विभक्तिः अस्माभिः कृतम् अस्ति तदा लुप्तस्यापि तस्य विभक्ते तत्र सुबन्तत्वादेव अर्थवत्ता अस्ति, अथवा उताहो पदत्वम् अस्त्येव। तदेव लिखितम्, एतत् पूर्वभागस्य विभक्त्युत्पत्तिम् अनपेक्ष्य स्वातन्त्र्येण प्रयोगानर्हत्वात्। यदि विभक्ति उत्पत्तिम् अनपेक्ष्य विभक्तिर् न भविष्यति तदा यदि क्रियते, यथा उदाहरणम् औ विभक्ते प्राक्, यदा सुप् विभक्तेर् लुक् कृतः, राम राम रामसु रामसु, इदानीं समासे कृते विभक्तेर् लुक् कृतः, इदानीं तु तत्र विभक्तिर् नास्ति, अतः अस्यां परिस्थितौ स्वातन्त्र्येण प्रयोगार्हत्वम्। परञ्च यदि विभक्ति क्रियते चेत् तदा विभक्त्या एव बोधः। तदेव लिखितम् अस्ति, अतएव एतत् पूर्वभागस्य विभक्ति उत्पत्तिम् अनपेक्ष्य, उत्पत्ति भविष्यति तस्य अपेक्षां विनैव राम राम एतावस्थायां स्वातन्त्र्येण प्रयोग अनर्हत्वम्। प्रयोग तस्य प्रयोग एव न भविष्यति, राम राम इत्यस्य प्रयोगः भवति वा? न भवति, परञ्च बहुपटवः इत्यत्र भवति, अतः तत्र तु स्वातन्त्र्येण प्रयोगार्हत्वं स्वीक्रियते, परञ्च अत्र तु प्रयोगार्हता न भविष्यति इति। अतः अनुग्रह संभवः, अतएव न प्रत्येकं तदुत्पत्तिः। एतेन किं भवति? प्रत्येकं न तदुत्पत्तिः। औ विभक्ति क्रियते तो औ विभक्ति प्रत्येकं न क्रियते। समुदाये शक्ति अस्ति, अतः समुदायस्य अन्ते विभक्ति क्रियते। प्रत्येकम् अर्थवत्वात् सदपि समासः कर्ता अस्ति, समुदाये शक्ति अस्ति, अतः समुदायस्य अन्ते एव विभक्तिर्भविष्यति। प्रत्येकस्य अर्थवत्ता अस्माभिः स्वातन्त्र्येण प्रयोगार्थत्वात् स्वीकृत्य तत्र विभक्तिः न करिष्यते इति। अन्यथा द्वन्द्वोच्छेदो न लोपाद्यनापत्तिश्च इति भावः। अन्यथा द्वन्द्वोच्छेदो न लोपापत्याद्यापत्तिश्च। यदि एवं क्रियते, प्रत्येकस्य पदसंज्ञा अस्माभिः स्वीक्रियते चेत्, पदसंज्ञा तु अस्त्येव, पदसंज्ञा तु अस्त्येव, परञ्च स्वातन्त्र्येण प्रयोगार्हता अस्माभिः नाङ्गीक्रियते। पदसंज्ञा तु अस्त्येव, यदि पदसंज्ञा न स्वीक्रियते चेत् राजन् पुरुषः इत्यत्र न लोपः न स्यात्। पदसंज्ञा तु अस्त्येव, परञ्च स्वातन्त्र्येण प्रयोगार्हता नास्ति। केवल राजन् पदस्य पृथक्तया प्रयोगः कर्तुं न शक्यते। राजन् राजपुरुषः घटकीभूतस्य राजन् पदस्य पृथक्तया प्रयोगः कर्तुं न शक्यते इति। परञ्च पदसंज्ञा तु तत्रापि भवत्येव, अतएव न लोपः प्रातिपदिकान्तस्य इति सूत्रेण तत्र नकारस्य किं भवति? लोपः भवत्येव। पदसंज्ञा न क्रियते चेत् तदा लोप एव न प्राप्नोति इति। अन्यथा द्वन्द्वोच्छेदो न लोपाद्यापत्तिश्च। न लोपाद्यापत्ति अत्र न, राजन्यस्य इत्यादिषु स्थलेषु भविष्यति इति। किञ्च यदि प्रत्येक कृतेपि समासे प्रत्येकं शक्ति स्वीक्रियते तदा द्वन्द्व समासकरणस्य फलं किमस्ति? द्वन्द्व समासस्तु अस्माभिः कृते समुदाये शक्ति स्यात् एतदर्थं। यदि समासे कृतेपि समुदाये शक्तिम् अस्वीकृत्य प्रत्येकम् अवयवे शक्ति अङ्गीक्रियते तदा द्वन्द्व समासकरणस्य फलं किमपि नास्ति।
अतएव स्वातन्त्र्येण प्रयोगार्हत्वम् अत्र स्वीक्रियताम् इति आवश्यकं नास्ति इति। किञ्च अग्रे अस्ति यानि स्वरूपाणि एव। इदानीं मूलस्य व्याख्यानम् अस्ति। मूले सिद्धान्तकौमुद्यां लिखितम् अस्ति एवकारस्य अनुकर्षणबलादिति। तस्य व्याख्यानं यानि स्वरूपाणि एव तेषाम् एकविभक्तौ परतः एकशेषः इति। इदानीं भवन्तः पश्यन्तु, मूलं यदा आसीत् यद् एकविभक्तौ इत्यस्य आवृत्ति, तदा अर्थद्वयं भविष्यति। एकविभक्तौ स्वरूपाणि एव दृष्टानि। एकविभक्तौ नाम समानविभक्तौ स्वरूपाणि एव दृष्टानि। तेषाम् एकशिष्यते एकविभक्तौ परतः। एतादृश अर्थः कथम्? एकविभक्तौ इत्यस्य यदा आवृत्ति क्रियते तदा। अस्ति न वा? यही एवं व्याख्यानं कृतं तेषां कृते इदानीम् उच्यते। पश्यन्तु यत्किञ्च तेषाम् एकविभक्तौ परतः एकशेष इति एतादृश अर्थः येन स्वीकृतः तान् प्रति उच्यते मानाभावात्। अत्र आवृत्तिकरणे प्रमाणं नास्ति। अतः प्रमाणं नास्ति चेत् तदा आवृत्ति कर्तुं न शक्यते। ईषदपि अस्माभिः किमपि तथा कर्तुं न शक्यते यत्र भाष्यकारस्य मतिः सम्मतिर्वा न स्यादिति। वदति किञ्च भाष्ये अनुक्तत्वादिति। तत्र अस्माभिः प्रमाणं किम् अन्वेष्यते? भाष्यकारेण क्वचित् उक्तं वा? तदा वदति नहीं, भाष्यकारेण तु न उक्तं, तदा त्वया न स्वीकार्यम्। यतोहि मध्ये मध्ये उच्यते, कश्चित् वदति एवं कर्तव्यं। सत्यम्, अपानीयं तु भवति। एतदपि अस्माभिः द्रष्टव्यम्, अपाननीयं न भवेत्। अतः यदि आवृत्तौ भाष्यकारस्य कथनं नास्ति चेत् तदा अस्माभिः आवृत्ति कर्तुं न शक्यते इति। किञ्च आवृत्तौ प्रत्यासक्ति न्यायेन यस्यां विभक्तौ एकशेषः तस्यां विभक्तौ यानि स्वरूपाण्येव तेषाम् इत्यर्थापत्या व्यामादौ एकशेषापत्तिः। एतदपि वाक्यं ध्यानेन अस्माभिः चिन्तनीयम्। वदति यदि आवृत्ति क्रियते तदा एतादृश अर्थः अवगम्यते। कीदृश अर्थः? वदति आवृत्तौ प्रत्यासक्ति न्यायेन किम् अर्थः? कीदृश? यस्यां विभक्तौ एकशेषः तस्यां विभक्तौ यानि स्वरूपाणि एव तेषाम् एकशेषः इति अर्थः। तदा मातृभ्याम् अस्यां विभक्तौ एकशेषः इदानीम् अस्माभिः कर्तुम् ईप्स्यते। तदा अस्यां विभक्तौ द्वयोः अपि पदयोः समानमेव रूपम् अस्ति। तदा तु अत्र एकशेषः भवितुमर्हति। तत्कृतेपि द्रविण प्राणायामे यत्र वार्यम् आसीत् तत् न वार्यते। यतोहि अर्थः भवति किं लिखितम् अस्ति अर्थे? यस्यां विभक्तौ एकशेषः त्वभ्यामी एकशेषः इदानीम् ईप्स्यते। तभ्यामी तु द्वयोरपि पदयोः मातृभ्याम् इति समानमेव रूपम् अस्ति। पुनरग्रे अस्ति तस्यां विभक्तौ यानि स्वरूपाणि एव। वदति सत्यम्, अस्यां विभक्तौ स्वरूपाणि एव अस्ति। न तु एकशेषः प्राप्नोति, परञ्च एकशेषः अस्माभिः न क्रियते इति। अतः कृतावपि आवृत्तौ एतादृश अर्थकल्पनेन मातृभ्याम् इत्यत्र तु एकशेषस्य प्राप्तिरेव अस्ति। अतः भ्याम् आदौ एकशेषापत्तिः। सम्यक् अस्ति? सम्यक् अस्ति? आपत्तिः अस्ति। अस्माभिः न इष्यते, परञ्च आपत्तिः भविष्यति।
अप्रातिपदिकैकशेषे मातृमात्रो प्रच्छेदो वक्तव्यः इति वार्तिकेन व्यामादपि तद अभावस्यैव इष्टत्वानुमानः। परञ्च वार्तिकं यदि अस्माभिः क्रियते तदा वदति मातृ मातृ जन्यवाची परिचेत्रिवाची एतद्वयं यदि पदं स्यात् क्वापि एतयोः एकशेषः न भविष्यति। यतं तदा कृतेन वार्तिकेन तु सर्वत्र एकशेषस्य निषेधः तदेव इष्टमपि अस्ति, तदेव लिखितम् अस्ति। तद् इति वार्तिकेन व्यामादावपि तद् अभावस्यैव इष्टत्व अनुमानात्। मातृव्याम् इत्यत्रापि एकशेषः मास्तु इत्येव अस्माकम् इष्टम् अस्ति, इत्येव अस्माभिः अनुमेयमपि वर्तते इति। फलमिति समुदाय फलमिति इत्यस्य मूले द्रष्टव्यम्। मूले न दृष्टं चेत् क्लेशः स्यात्। मूलं पश्यन्तु, तत्रैव लिखितम् अस्ति आवृतौ मानाभावात्। तस्य समाधानं जातं विभक्तेरेकशेषस्य विशेषणत्वे फलाभावात्। विभक्तेरेकशेषस्य अर्थात् यने विभक्तौ एव एकशेष एतादृशे यदि एतादृशं यदि विशेषणं दीयते चेत् तदा किमपि फलं नास्ति। इदानीं फलाभावस्य इत्यत्र शब्देन्दुशेखरे पश्यन्तु, शब्दरत्ने पश्यन्तु। एकम् उदाहरणम् अस्ति पयः पयो जरयति। पयः पयो जरयति। पयः शब्दस्य रूपाणि तु अस्माभिः ज्ञायन्ते एव। पयः पयसि पयांसि। कस्यापि विभक्तेः एतद् रूपं प्रथमा द्वितीयायाः अपि समानमेव अस्ति। भवन्तः पश्यन्तु, एकं पदं प्रथमान्तम् अस्ति, अद्वितीयं पदं द्वितीयान्तम् अस्ति, अस्ति न वा? परञ्च समानम् एव रूपम् अस्ति। रूपं तु समानम् अस्ति, एकशेषकरणाय तु भवता उक्तं रूपं समानं भवेत्, कारकं किमपि स्यात् अपेक्षैव नास्ति। एकत्र कर्तृत्वम् अपरत्र कर्मत्वं, तथापि अत्र रूपं समानं वर्तते। तदा वच्यते अयि भो अत्रापि सा विवक्षा नास्ति। सा विवक्षा तु समाना विभक्तिर्यत्र भवति तत्रैव सा विवक्षा भवति। अतः इदानीं विभक्ति योगेन एकत्र प्रथमा अपरत्र द्वितीया, सा विवक्षा नास्ति। यथा यत्र यत्र सा विवक्षा भवति तत्र तत्र द्वन्द्व, तत्रैव एकशेषस्य प्रसक्तिः। एक सा विवक्षाया अभावात् यथा द्वन्द्वस्य प्रवृत्तिर्न तथा एकशेषस्यापि प्रवृत्तिर्न। अतः केवल आनुपूर्वे स्वरूपे सति समान विभक्तौ इति यदि न क्रियते चेत् तदा अत्रापि एकशेषः भवितुमर्हति। परञ्च यत्र एकशेषः करिष्यते चेत् तदा विभक्तिरपि समाना अपेक्षिता स्यात्। अत्र विभक्ति समाना नास्ति। एकत्र प्रथमा विभक्ति अस्ति, अपरत्र द्वितीया विभक्तिरस्ति। तन्न च पयो पयो जरयति इत्यादि व्यावृत्ति फलं स्वरूपाणां यदि क्रियते चेत् तदा अत्र व्यावृत्तिर्न भविष्यति इति फलं न इति न च वाच्यम्। एतदपि फलं यापि एकशेषः न क्रियते न च इति कृतं, यतोहि अग्रे समाधानं दत्तमस्ति। सः विवक्षायाम् इत्यस्य आवश्यकत्वात्। मया उत्तरं तु पूर्वमेव दत्तमासीत्। अत्रापि सा विवक्षा स्यात्, तदा सा विवक्षा नास्ति चेत् तदा अत्र एकशेषः भवितुं नार्हति। अन्यथा पयः पयो नयति इत्यत्र गौणमुख्यकर्मणोरेकशेषापत्तेः। वदतु, यद्येवं न स्वीक्रियते चेत् तदा पयः पयो नयति। अत्र णीय प्रापणे धातु वर्तते,
तद्विकर्मकेषु धातुषु ने धातु वर्तते। तद्विकर्मकः यत्र धातुर्भवति तत्र अकथितं च इति सूत्रेण अपादानिक अनाधिकारकम् अविवक्षीकृत्य तत्र कर्मकारकं क्रियते। अतः एकत्र गौणकर्म वर्तते। इदानीमपि विचिकित्सा भवति यत्र कर्मद्वयं स्यात् तथा तदा तत्र कथं वा अस्माभिः निर्णेतव्यं क्व मुख्यकर्म क्व च गौणकर्म इति। तदा तत्र समाधानं दीयते। अकथितं च इति सूत्रेणाभिहितं कर्म गौणकर्म उच्यते। तदतिरिक्तेन विहितं कर्म मुख्यकर्म विहिते। अतएव कर्तुरीप्सितमं कर्म इति सूत्रेण कर्म संज्ञा क्रियते अथवा तथा युक्तं चानीप्सितं वित्तनेन वा कर्म संज्ञा विधीयते। एतद्द्वयमपि मुख्यं कर्म परञ्च अकथितं च इति सूत्रेण यदि कर्म संज्ञा क्रियते तत्कृतं कर्म गौणकर्म उच्यते। वदति अयि भो कर्म अस्ति मुख्यं वा भवेत् गौणं वा भवेत् गौणं वा भवेत् का नो हानि। वदति एवं न वक्तव्यं। वाच्य परिवर्तन काले गौणे कर्मणि मुख्यादे प्रधाने निकृष्वः अस्ति न वा। तत्र विधानम् अस्ति यत्र वाक्ये कर्मद्वयं भवति चेत् तदा विचिकित्सा भवति वाच्य परिवर्तने। यत्र कस्मिन् कर्मणि प्रथमा स्यात् कस्मिन् कर्मणि द्वितीया स्यात् तदा अकथितं च इति सूत्रेण यदि कर्म संज्ञा क्रियते चेत् तदा दुह्यादिधातूनां योगे गौणे कर्मणि प्रथमा भवति। अवगतम्। अतः इदानीं वदति पयः पयोनयति इत्यत्र गौणमुख्यकर्मयो कर्मणो रेकशेषापत्ये। कर्म तु द्वयमस्ति। एक मुख्यकर्म अस्ति एक अपरं गौणकर्म अस्ति। परञ्च एकः प्रथमान्तम् अस्ति। अत्र गौणकर्म भवेत् मुख्यकर्म वा भवेत् एकं तु कर्म अस्ति एव परञ्च अपरं कर्म नास्ति। सा विवक्षा यापि नास्ति समाना विभक्ति यापि नास्ति। अतः यथा पयो जरयति इत्यत्र नैकशेष तथा पयो पयो नयति इत्यादावपि एकशेषस्य प्रसक्तिः नास्ति। अवगतम्। समान विभक्ति कृत्वा भावः। अवगतम्। पयो नयति पया प्रथमान्तम् पया पयो नयति इति प्रथमान्तम् एकं प्रथमान्तम् अपरं द्वितीयान्तम्। इदानीं जिज्ञासा भवति यदि कर्म संज्ञा कथं कृतम् इति चेत् तदा नि धातु अस्ति तस्मात् अत्र कर्म संज्ञा कृता वर्तते। तो कर्म संज्ञा एकत्र अस्ति समाना विभक्ति नास्ति। अतः समान विभक्ति भावात् सविवक्षा नास्ति। सविवक्षा भावात् अत्र एकशेषस्य प्राप्ति नास्ति इति। इदानीं टीकायां पश्येत् उभयोरपि कर्मत्वेन तत्र समुदायात् एकविभक्ते कर्तुं शक्यत्वेन विभक्तिपदेन व्यावर्त्या संभवेन सविवक्षायाम् एत्यावश्यकत्वमिति भावः। अत्र अन्यदपि फलम् अस्ति यत् एकम् अस्ति अधिकरणं मन्तव्यम्। एकं पया इति अधिकरणं मन्तव्यम्। एकं कर्मान्तं कर्म स्वीकार्यं यत् स्वयं कर्म अस्ति तत्र कर्म अस्ति एव। एकं यत् अधिकरणम् अस्ति तत्र अकथितं च इति सूत्रेण कर्म संज्ञा क्रियते। यत् अधिकरणम् आसीत् तस्य अकथितं च इति सूत्रेण यदि कर्म संज्ञा क्रियते चेत् तदा तत्रापि कर्म संज्ञा कर्मत्वम् उभयत्र। परञ्च इदानीं विचारः क्रियते सत्यपि कर्मत्वे एकत्र मुख्यं कर्म अपरत्र गौणकर्म। यथा सा विवक्षाया अभावात् स्वरूपाणाम् एकशेष इत्यत्र एकशेषः न द्वन्द्वः न क्रियते एकशेषो वा न क्रियते तथैव यापि गौणमुख्यो भेदत्वात् एकशेषः कर्तुं न शक्यते इति
तदेव लिखितम् अस्ति एक अन्यथा पयः पयो नयत् इत्यत्र गौण मुख्य कर्मणो यतो हि उभयं कर्म एव मया उक्तं कर्ता इति परञ्च मूले किं लिखितम् अस्ति गौण मुख्य कर्मणो रेकशेषापति एकं मुख्यं कर्म पय अपरं गौण कर्म पय आन पूर्वी समानः अस्ति परञ्च तत्र एकत्र मुख्यत्वम् अस्ति अपरत्र गौणत्वम् अस्ति अतः भेदात् अस्मात् भेदात् अत्र एकशेषः न क्रियते इति प्रथमम् उपरि पश्येत् देवदेव इत्यादौ अतिप्रसङ्गाच्च देवानां देवः देवेषु वा देवः अत्र षष्ठी तत्पुरुषः समासः क्रियते षष्ठी तत्पुरुषः समासः क्रियते चेत् तदा विरुद्ध विभक्तिकं पदम् अस्ति अतः सा विवक्षा नास्ति अतः समानेपि पदे एकशेषः न भवति यस्तने दिवसे मया उक्तमेव अतः देव देव इति अस्ति परञ्च अत्र तत्र द्वन्द्व समासः नास्ति तत्पुरुष समासः अस्ति अतएव अत्र तस्य एकशेषस्य प्रसक्तिरेव नास्ति तदेव देव इत्यादि वति प्रसंगाश्च ठीक हाँ पया पयो जरयति इत्यत्र यद्यपि तत्र एकः कर्तृसंज्ञकम् अपरं कर्मसंज्ञकम् तेन समानम् अस्ति परञ्च कारकं भिन्नम् अस्ति विभक्ति भिन्ना अस्ति इति कृत्वा नैकशेषः अन्यत् उदाहरणं द्वितीय उदाहरणं पुनः वदति अयि भो तत्र तु एकं कर्म आसीत् एकं कर्ता अत्र तु उभयं कर्म एव अस्ति अत्र कथं भेदः क्रियते तत्र अत्र मुख्यगौणतया भेदः दृश्यते यतम् अतएव उक्तं यतो हि यदि अकथितं क्रियते चेत् अपादानादि स्वपि कर्म संज्ञा तो उभयत्र कर्म इति यद्यपि सन्देहः जातः ममापि एकं कर्तृत्वमपि वक्तुमर्हति परञ्च मूले लिखितमस्ति गौणमुख्यकर्मणोः एकशेषः उदाहरणं दत्तमस्ति अतः अस्माभिः इदानीम् अनुमेयं यद् उभयमपि कर्म एव अस्ति एकं मुख्यमस्ति अपरं च गौणकर्म अस्ति देवस्य देवानां देव देवस्य देवस्य यदि क्रियते चेत् तदा देवो भवत्येव देवौ यतोहि तत् समान अस्ति विवक्षा स विवक्षा अस्ति तत् देवो भवत्येव देवा देवौ देवा इत्यत्र देव अस्त्येव पया पयो जरयति इत्यस्य तत्र जरयति इति अणियन्तस्य प्रयोगः अस्ति तत्र पय कर्तृकं पय कर्मकं तत्र इदानीं जीर्णीभावः इति अर्थः अस्ति तत् एकत्र कर्तृत्वम् अस्ति एकत्र कर्मत्वम् अस्ति तत्र पय एव कर्ता अपय एव कर्म वर्ज पदद्वयम् अस्ति पय एव कर्ता अपय एव कर्म इति अभिप्रायः अस्ति अत्र दृष्टान्तम् एवं दत्तम् अस्ति समानम् अस्ति स्वरूपेण परञ्च स्वरूपेण समानं सदपि विभक्ति समाना नास्ति सा विवक्षा नास्ति अतः कर्तुं न शक्यते छात्र छात्र मध्यापयेत् इदानीं पश्यन्तु छात्र छात्र मध्यापयेत् छात्रः अपि अस्ति प्रथमान्तं छात्रम् अस्ति द्वितीयान्तम् अत्र तु स्वरूपभेदः परञ्च पया पयो जरति इत्यादि स्वरूपभेदः नास्ति अतः समानस्वरूपत्वात् तत्र प्राप्तिः अस्ति प्राप्तिर्दर्शनम् अस्ति तत्र समाधाने क्रियते टीकायां पश्येत् टीकायाम् इदानीम् अस्ति देवदेव इति असह विवक्षायाम् अपि एकशेषे तत्पुरुषादि विषयेपि तदापत्तिरिति भावः समाधानं मया उक्तं दृष्टं असह विवक्षायाम् अपि यदि क्रियते एकशेषः तदा देवदेव इत्यत्र तत्पुरुषः अस्ति देवानां देव देवेषु वा देव तदा अत्रापि एकशेषस्य प्राप्तिरासीदेव असह विवक्षायामपि एकशेषे तत्पुरुषादि विषये अत्र का समासः अस्ति देवदेव इत्यत्र तत्पुरुषः अस्ति आदिपदेन बहुव्रीरपि न ग्राह्यम् इति तोनुं धातु इत्यत्र एति विषयेपि तदापत्तिरिति भावः तत्रापि समुदायात् एक विभक्ते सत्वात्
तदेव देवः इत्यत्र इदानीं विभक्तिः कस्मात् कृता अस्ति? समुदायात्। देवानां देवः आसीत्, तत्र षष्ठी इति सूत्रेण मन्ये समासः कृतः। एवं पूर्वस्य विभक्ते लुक् जाता, पुनः एक देशविगत न्यायेन प्रातिपदिकत्वं स्वीकृत्य पुनश्च तत्र विभक्तिरानीता। तत्समुदाये अस्ति, तत्समानं तु दृश्यते एव, परञ्च इदानीम् अस्माभिः अन्विष्यते यत् पूर्वं विभक्तिः कः आसीत्, समाना आसीत्, भिन्ना वा, समासः पूर्वं कः आसीत्, अन्विष्यते। अन्वेषणानन्तरं ज्ञायते अत्र तु सह विवक्षा नास्ति, अतएव सह विवक्षायाः अभावात् अत्र एक शेषः न। यदि तत्रापि समुदायात् एक विभक्ते सब असह विवक्षायामपि एक शेषे तत्पुरुषादि विषयेपि तदापत्ति इति भावः। तत्रापि समुदायात् एक विभक्ते सत्वात्। इदानीं समुदायात् एक विभक्तिरेव अस्ति, अतः अत्रापि समान विभक्तौ परतः समानमेव रूपम् अस्ति, एकशेषेण भाव्यं, परञ्च वदति नहि अत्र तु सा विवक्षा नास्ति, अतएव एकशेषः भवितुं नार्हति इति प्रसङ्गात्। प्रत्युत आवृत्त्या उभय विशेषणत्वे वेक्षाणां समूहो वेक्षम् इति न सिद्ध्येदिति। तथा ही अपेक्षा इति स्थिते अंतरंगानपि विधिं बहिरंगो इति लुकि कृते विभक्ति परत्वाभावात् एकशेषो नस्य लुप्ते प्रत्यय लक्षणाभावात्। इदानीं मूलं द्रष्टव्यं, तदनन्तरं शब्दरत्नस्य चर्चा क्रियते। वदति अयि भोः एक विभक्तौ इत्यस्य यदि आवृत्ति स्वीक्रियते चेत् तदा अन्यत्रापि दोषः दृश्यते। वीक्षाणां समूहः वैक्षम्, वीक्षाणां समूहः वैक्षम्, समूह अर्थे अण् क्रियते। यथा काकानां समूहः काकं, तस्य समूहः इति सूत्रम् अस्ति, तथैव वीक्षाणां समूहः वैक्षम्। अत्र वीक्षाणां बहुवचनम् आसीत्, बहुवचनं कथमिति वदति अयि भोः वीक्षा च तेषां वीक्षाणाम् अस्ति न वा समूह। तो समूहे जाते तत्र आम विभक्ते लुक् जातं, तेन वदति वीक्षा इति। वीक्षाणाम् आसीत् आम विभक्तौ सत्यं, तत्र समानम् एव पदं वीक्षा वीक्षा वीक्षा, तदा स्वरूपाणाम् एकशेष इति सूत्रेण किं जातम्? एकशेषः जातः। तेन वीक्षा इति पश्यन्तु, इदानीं समूहे प्रत्ययः कृतः अस्ति, अतएव तेन प्रत्ययेन समूहस्य बोधः जायते। विभक्तिः भवेत् न वा भवेत्, शब्दः एकः स्यात् अनेको वा आपत्तिर्नास्ति, यतोहि समूहे अर्थे अत्र अण् प्रत्ययः कृतः अस्ति, अतः कृतेन अनेन अण् प्रत्ययेन समूह अर्थस्य बोधः जायते एव। तथा च भिक्षा इति स्थिते अंतरंगान् अपि विधीन् बहिरंगो लुक् बाधते। अंतरंगान् अपि विधीन् बहिरंगो लुक् बाधते। तदा भिक्षा आम अत्र आम विभक्ति आसीत्, तस्य लुक् जातः। यतोहि अण् प्रत्ययः यदा क्रियते चेत् तदा कृत् तद्धित् समासाश्च इति सूत्रं प्रवर्तते। तत्समास तद्धितान्तत्वम् अस्ति एव, तद्धितान्ते जाते तत्र प्रातिपदिक संज्ञा भविष्यति, एवं सुबोधात् प्रातिपदिकयो इति सूत्रेण किं भविष्यति? लुक् अस्ति। त अन्तरान् अपि विधीन् बहिरंगो लुक् बाधते। लुक् यदि बहिरंगमपि स्यात् तदापि बलवत् भवति, अन्यदन्तरंगं सदपि। अतः आम इत्यास्याः विभक्ते लुक् अंतरंगत्वात् पूर्वं जातम्। वीक्षा इति स्थिते अंतरंगान् अपि विधीन्
बहिरंग इति अर्थात बहिरंगो बाधते इति लुकी करते विभक्ति परत्वाभावात् एकशेषो न स्यात्। अभिप्राय अस्ति भवद्भिरुक्तम् एक विभक्तौ इत्यस्य आवृत्ति अस्ति। आवृत्ति अस्ति इत्यस्य अर्थः आसीत् यस्यां यत्र यस्यां विभक्तौ एकशेषः ईप्सितः तत्र एकशेषो परतः एक विभक्तौ परतः अतः तो विभक्ति अस्त्येव नहीं विभक्तेर् लुकालुप्तत्वात् विभक्ते अविद्यमानत्वात् एक विभक्तौ परतः इत्यस्य अविद्यमानत्वात् अत्र तो किम एक से आदेव नहीं एक से तु वक्तुं नार्हति परन्तु एक से अस्ति अतः विभक्तौ परतः इति यः अर्थः प्राच्ये नैर्वैयाकरणे कृता स अर्थः सुसंगतः नास्ति। अवगतम्? इदानीं विभक्तिः नावलोक्यते पूर्वं लुकालुप्तत्वात् वदति अयि भो या विभक्ति लुक् कृता अस्ति प्रत्ययलोपे प्रत्ययलक्षणम् इति सूत्रेण तस्य विभक्ते ज्ञानं भविष्यति वदति अत्र प्रत्ययलोपे प्रत्ययलक्षणं भवितुं नार्हति। वदति किं लिखति लुकि कृते विवाह लुप्ते प्रत्यय लक्षणाभावात् अत्र प्रत्ययलोपे प्रत्ययलक्षणम् इति कर्तुं न शक्यते। अतएव प्रत्यये परतः विभक्तौ परतः इति यः अर्थः तदनुसारं नास्ति अतः एक शेषः भवितुं नार्हति। एतेन सिद्ध्यति यत् एक विभक्तौ इत्यस्य आवृत्ति विषये येषां पक्षः आसीत् स पक्षः समीचीनः नास्ति। अवगतम्? परंतु हाँ यहाँ अत्र विभक्ति लुप्त प्रागे एक शेषः जाता है। हाँ अत्र विभक्ति लुप्त प्रागे एक शेषः जाता है। हाँ तर्हि अत्र न विभक्ति लोग एक शेषः न जाता। हाँ राम राम इति जातं राम राम विभक्तिर् जातं राम भिक्षा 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 आम आसीत्। हाँ एक शेषे कृते भिक्षा आम आम मत त्यजतु भिक्षा भिक्षा अस्ति भिक्षा भिक्षा आम इति न भिक्षा च अस्माभिः कृतम्। इदानीम् आम तु तदा करिष्यते यदा पृथक् समुदाये बहुत्वं स्यात्। इदानीम् एकैकं स्यात् तदा आम न कर्तुं शक्यते। भिक्षा च अस्ति समासः कृतः लुक् जातः विभक्तौ नास्ति विभक्तौ परतः नास्ति चेत् एकशेषः कर्तुं न शक्यते। भवता उक्तं विभक्तौ परतः एकशेषः कथम् आनीयताम्? प्रथमं लुप्तः अस्ति स्थानिवत् भावेनापि नानेतुं शक्यते। परञ्च यदि आवृत्तिः न स्वीक्रियते चेत् तदा स्वरूपाणि एव दृष्टानि स्वरूपं तु दृश्यते एव विभक्तौ स्यान्न वा स्यात् अपेक्षैव नास्ति एकशेषः कर्तुं शक्यते। अवगतं? तदेव अस्ति। पुनः किञ्च रामौ इत्यादौ परत्वात् नित्यत्वात् च वृद्धिरेचि इत्येकशेषे कृते विभक्ति परत्वाभावात् एकशेषो न स्यात्। अन्यदपि इदानीम् अस्ति अस्तु प्रसिद्धम् उदाहरणम् अस्ति रामौ इति। रामौ राम राम जातं रामश्च इति जातं रामश्च इति जातम् अस्ति। पुनश्च स्वरूप विभक्ति समासे जाते विभक्ते लुकि जाते राम इति समस्तस्तु अत्यवधं समासः अतएव रामो भवति। कुतः एक शेषः अस्ति वा समास द्वन्द्व समास तस्य एक शेषः कृतः अस्ति। एक शेषोऽपि समासस्य अङ्गम् अस्ति एव न चार्ते द्वन्द्व इति सूत्रेण समासः क्रियते। हाँ न द्वन्द्वे शेषे तो द्वन्द्वः न कृतः परञ्च यत्र यत्र द्वन्द्वस्य अवसरः अस्ति एकशेषोऽपि समासस्य अङ्गीभूतमेव अस्ति न
चार्थे द्वन्द्व इति सूत्रेण द्वन्द्वसमासः क्रियते। तत्र द्वन्द्वसमासः कतिविधः अस्ति, तत्र अवान्तरभेदः क्रियते चेत् समुच्चय अन्वाच्य इतरेतर योग इति। इतरेतर योगे अस्माभिः द्वन्द्व इतरेतरस्य योगस्य यत्र प्राप्तिः अस्ति तत्र समान विभक्तौ सत्याम् एक चर्चा क्रियते। समासस्तु अस्ति एव, अवगतम्? राम रामश्च रामश्च इति समासः जातः, स्वरूपाणाम् एक शेष इति एक शेषः कृतः। अब समासः न कृतः, समासस्य विषयः अस्ति, एक शेषः कृतः, एक शेषे कृते राम इति जातम्। इदानीम् अस्माभिः अवलोक्यते समुदायात् द्वित्वस्य बोधः। समुदायात् द्वित्वस्य यदि बोधः स्यात् तदा औ इति आनीयते। तदेव लिखितम् अस्ति रामौ इत्यादौ परत्वात् नित्यत्वात् वृद्धिरेचि इत्येकादेशे कृते राम औ इति अस्ति। राम औ परत्वात् नित्यत्वात् वृद्धिरेचि इति सूत्रेण एक रूपं तु मया पूर्वं साधितमेव, तत्र बहु चर्चा अपेक्षिता नास्ति। तदा किं जातं? रामौ इति किं जातं? रामौ इति विभक्ति परत्वा भावात् एक शेषो न। इदानीं कश्चित् एवं वदति अयि भो राम राम अस्ति विभक्तिर्लोक जातः, इदानीं भवता उच्यते विभक्तौ परतः एक शेषः, इदानीम् एक शेषः न कार्यः, औ आगमिष्यति तदनन्तरम् एक शेषं करिष्यामि। भवतां पक्षः अस्ति एक विभक्तौ परतः एव, यदि एवं क्रियते चेत् इदानीं नास्ति, प्रतीक्षा करिष्यते, यदा आगमिष्यति तदा करिष्यामि। औ आगता, औ विभक्ति आगता, आगतायां सत्यां वदति अयि भो एक शेषः कार्यः, विभक्ति अस्ति परस्मिन् एक शेषः कार्यः, तदा वदति विराम। इदानीं वृद्धिरेचिरागच्छति, वृद्धिरेचि बलीयसी वर्तते, परत्वात् बलवत् अस्ति, एकादेशे कृते तद वृद्धिरेचेर् बलवत्वात् एकादेशः जातः, एकादेशः जातः तदा राम रामौ इति किं जातं? राम रामौ इति। इदानीं विभक्तौ परतः स्वरूपं नास्ति, वदति अयि भो औ इति निष्कासयति, वदति निष्कासनं करिष्यामि चेत् रामघटकस्य अकारस्य निष्कासनं भविष्यति, फेविक्विक् अस्ति। इदानीम् औ इत्यनेन यत् कृतः अस्ति तत्कृते वृद्धिरेचे पुनः यदि निर्गमनं स्यात् तदा रामघटकस्य जो हि अवयव अकारः सोऽपि गमिष्यति। तदेव लिखितमस्ति एकशेषो न स्यात् उभयता आश्रयणे नान्तादिवत् भावः भावादिति। वदति यत् तत्र अन्तवत् भावः कर्तव्यः, अन्तादिवत् चेति सूत्रम् अस्ति, योऽयम् एकादेशः पूर्वस्य अन्तवत् अपरस्य आदिवत्। अन्तवत् भावेन औ इत्यस्य निष्कासनं कृत्वा एवं च विभक्तौ परतः भविष्यति, तदा वदति उभयता आश्रयणे नान्तादिवत्, यत्र उभयोः पूर्वपरयोः एकः कश्चन आदेशः क्रियते तत्र अन्तादिवत् भावो न भवति। न भवति चेत् तदा तु एक शेषः भवितुं नार्हति। अतः अनेके दोषाः इदानीं प्रदर्श्यन्ते इति मूलम् इति भावात् इति। इदानीं अधः शब्दरत्नं वयं पठामः। शब्दरत्नं एक शब्दरत्ने भैक्षम् इत्यत्र ननु अनेक बोधक भिक्षा शब्दात् अणि भैक्ष्य सिद्धिरस्ति इति जातमेव। भिक्षाणां समूहो भैक्षमिति शिक्षा अस्ति, तत्र अण् प्रत्ययः जातः अस्ति, तत्र तथाहि इत्यस्य उपरिष्टात् यद् वाक्यं मूले अस्ति तस्य आवृत्तिः क्रियते। एकशेषारम्भे एकशेषं विना तादृशस्य ज्ञानः सम्भवः इति। यदि एक शेषः न क्रियते चेत् तदा तत्र बहुत्वस्य यः बोधः अस्ति स बोधः भवितुं नार्हति इति। यतोहि तत्र अण् प्रत्ययेन बहुत्वस्य बोधः अस्ति, अण् प्रत्ययः कृतः तत्र भैक्षम् इत्यत्र एकेनैव भिक्षा पदेन बहुत्वस्य बोधः जायते, एक कृते एक शेषे। अतः इदानीं
उच्यते एक शेषारंभे एक शेषं विना यदि एक शेष न क्रियते चेत् तादृशस्य ज्ञानासंभवः इति भावः तादृश समूह रूपस्य अर्थस्य या बोधः स भवितुं नार्हति इति विभक्ति परत्वाभावात् हाँ परत्वात् नित्यत्वाच्च आदिवृद्धौ सारूप्येन अभावाच्च इत्यपि बोध्यम् इदानीं वदति भिक्षा अस्ति तब भिक्षा अस्ति चेत् तदा भासंज्ञा क्रियते अयस्येति च इति सूत्रेण किं क्रियते अकारस्य लोपः अतः प्रागेव तद्धिते स्वचामादे इति सूत्रेण आदिवृद्धि क्रियते तदेव निमित्तं विभक्ति परत्वाभावात् परत्वात् नित्यत्वात् आदिवृद्धौ यदि आदिवृद्धौ क्रियते चेत् तदा तु एकं किं भविष्यति वैक्षम् यदि इदानीम् एक शेषः न कृतः अस्ति चेत् तदा पूर्वस्मिन् भविष्यति भिक्षा तद्वयोः समानं रूपं नास्ति समानं नास्ति चेत् तदा भैक्षम् इति रूपं भवितुं नार्हति अतः कश्चित् एवम् उक्तवान् यत् पूर्वम् एक शेषः कार्यः तदनन्तरं प्रत्यादिकं कार्यं तत्र क्रियते न एवं कर्तुं न शक्यते यत् वृद्धिकार्यम् अस्ति तत्परत्वात् बलवत्वम् अस्ति अतः विलिखितम् अस्ति परत्वात् नित्यत्वाच्च आदिवृद्धौ सारूप्याभावात् तत् प्रथमं द्वितीयं यत् अस्ति तत्तु भिक्षा अतृतीयं भविष्यति वैक्ष इति त्रिषु सारूप्यं न भवति अतः एक शेषः भवितुं नार्हति अविरवि कन्यावेन समाधानं तु किमस्ति अच्छा अविरविकन्यायेन समाधानं तु लक्षणैक चक्षुष्केर्दुर्गेयम् एकं भवति लक्षणैक चक्षुष्कः एकः भवति लक्ष्यैक चक्षुष्कः मन्ये कर्तव्य समासस्य इति सूत्रस्य लघु शब्देन्दुशेखरेपि अस्य चर्चा भवति तल्लक्षणम् एव एकं चक्षु यस्य स लक्षणैक चक्षुष्कः एकं भवति लक्ष्यम् एव एकं चक्षुर्यस्य स लक्ष्यैक चक्षुष्कः यदा काव्यप्रकाशस्य अध्ययनं क्रियते तदा काव्यस्य यद् सन्दर्भः अस्ति कारणता विषये तत्र काव्यस्य कारणत्रिकम् अस्माभिः स्वीक्रियते त्रयः समुदिता हेतु इति तत्र काव्यप्रकाशे व्याख्यायम् अस्ति तद्वदति त्रयः समुदिता हेतु तत्रयः इति बहुवचनं हेतुरिति एकवचनं तत्र समानं नास्ति अभेदान्वयः भवितुं नार्हति अभेदान्वयः भवितुं नार्हति इति कथम् अस्ति इति तदा वदति इदानीम् असमान विभक्तावपि अभेदान्वयः असमान विभक्तावपि अभेदान्वयः कथमिति काव्य प्रकाशकारस्य वाक्य दर्शनात् साहित्यिका वदन्ति नाहं पाणिनि सूत्रं वेद्मि नाहं महाभाष्यम् अधीतवान् काव्य प्रकाशकारेण एतल्लिखितम् अस्ति तत् समीचीनम् अस्ति अहं लक्ष्यं पश्यामि न भवतां लक्षणं सूत्रमिति काव्य प्रकाशकारेण यद् वाक्यं कृतं यल्लक्ष्यं दृश्यते तदेव चक्षुः येषां ते लक्ष्यैक चक्षुष्काः अतएव अस्माभिः एवं समाधानं दीयते व्युत्पत्तिवादी ग्रन्थेषु समाधानं तत्र दत्तमस्ति अत्र त्रितय समुदाय एव कारणत्वम् अंगीक्रियते
शक्तिर निपुणता अभ्यास त्रयाणाम यदि एकत्र समवाय अस्ति चेत् तदा एव काव्यसूत्पत्तिर्भवतुमर्हति। एकस्मिन् कस्मिंश्चित् जने काव्यकरणस्य शक्तिरस्ति। ठीक है, परंच निपुणता नास्ति, अभ्यासः न क्रियते भवितुं नार्हति। एकेन अभ्यासः क्रियते रात्रं दिवं जतौ तु वंशस्तमुदीरितौ जडौ इत्यादिकम् अभ्यासः क्रियते। प्रातः काल यावदपि नैकोऽपि श्लोकः तेन विरच्यते। अतः यदि शक्तिरपि स्यात् तस्मिन्नेव जने, निपुणतापि स्यात् तस्मिन् जने, अभ्यासोऽपि तेनैव क्रियते। एतत् तृतीयं समुदायरूपत्वेन यदि स्यात् तदा एव कार्यस्य उत्पत्तिर्भविष्यति इति बोधनाय हेतु इति दत्तम् एकवचनम्। इति हेतुस्तदुद्भवे। तस्य व्याख्यानम् अस्ति काव्यप्रकाशकारेण, त्रयः समुदिता हेतु न तु हेतवः। हेतु एकवचनं कथं दत्तं? समुदायावच्छिन्नं तृतीय समुदायं यदि स्यात् तदा एव। मम अभिप्रायः अस्ति अस्माकं ये आप्ताः आचार्याः सन्ति मम्मटादयः, तेषां वाक्यं वचनमेव प्रमाणम् अस्ति, लक्ष्यमेव प्रमाणम् अस्ति। अतः तद्दृष्ट्वा अस्माभिः तादृशं लक्षणं स्वीक्रियते येन तेषां सुसङ्गतिः स्यादिति। परञ्च अस्माभिर्वैयाकरणैः लक्षणं स्मर्यते, अपन्नयं च न भवति। यदि पाणिनि सूत्रानुसारम् अस्ति चेत् सम्यक्, नो चेत् सम्यक् नास्ति इति। अतः क्वचित् लक्ष्यं दृष्ट्वा अनुमातव्यम् एतत् भवितुम् अर्हति, क्वचित् च लक्षणेन साधयितुं शक्यते इति। तदेव अत्र मूले दत्तम् अस्ति। अविरविक न्यायेन समाधानं तु लक्ष्य, अस्य न्यायस्य स्पष्टीकरणं श्वः करिष्यते। समाधानं तु लक्षणैकचक्षुष्कैर् दुर्गेयम्। लक्षणैकचक्षुष्कैः अर्थात् लक्षणम् एव चक्षुः येषाम् अस्ति तैः एतस्य समाधानं कर्तुं न शक्यते। अस्य अभिप्रायम् अस्ति चक्षुरभिरपि यद् उच्यते तदपि अस्माभिः प्रमाणत्वेन अङ्गीकार्यम्। सीतायाः पतये नमः। सीतायाः पतये कथम्? हर्षप्रयोगः अस्ति न वा? रामायणे एतत् प्रयोगः, एतादृशः प्रयोगः अस्ति। अतएव पतिसमास एव ये संज्ञा भवति न वा? पतिसमास एव इव संज्ञा भवति। सीतायाः पतिः, अत्र तु समासः नास्ति, समासाभावः अस्ति, तदा गे संज्ञा भविष्यत्येव नहि। आगे संज्ञा नास्ति चेत् घेर् तु सूत्रेण गुणः न स्यात्। पतिङे, अत्र घेर् तु सूत्रेण गुणः, अगुणे कृते पत्ये एतो यमायावा इति अयादेशे पतये। सीतायाः पतिये कुतः दृश्यते? लक्ष्यं दृश्यते, अतः अस्माभिः आर्षप्रयोगत्वेन अङ्गीक्रियते। अतएव प्रातः काले चर्चाप्यासीत् अस्माभिः कदाचित् लक्ष्यानुसारी भाव्यं। विष्णवसु इत्यादि स्थलेषु, बहुपटु इत्यादि स्थलेषु सुबन्तस्य अभावेपि पूर्वपदस्य पदत्वम् अस्माभिः स्वातन्त्र्येण प्रयोगार्हत्वात् अङ्गीकृतम्। अतः लक्ष्यं दृष्ट्वापि लक्षणस्य प्रवृत्तिर्भवति, लक्षणस्य अनुमानम् अस्माभिः क्रियते इति। यत्र लक्ष्यं दृष्ट्वा क्रियते लक्ष्येक चक्षुष्क, यत्र लक्षणं दृष्ट्वा प्रवृत्तिर्भवति तस्य किं भवति? लक्षणेक चक्षुष्क इति। न च समर्थग्रहणेन परिनिष्ठित प्रातिपदिकात् तद्धितोत्पत्ते पूर्वम् एकशेषे पश्चात् तद्धित इति वाच्यम्। पुनः एकः अन्यः प्रसङ्गः आगतः, भवद्भिः ज्ञातव्यं। यावच्च
अखिला प्रसंगः अध्यापकेन न दृष्टः तावत् समाधातुं न शक्यते। समर्था पदविधि इति कश्चन प्रसंगः क्वापि अस्ति। तस्य प्रसंगः यदि भवद्भिः न ज्ञायते चेत् एत् अत्र वाक्यस्य समाधानं न कर्तुं शक्यते। तस्यापत्यम् इति सूत्रस्य यदि अभ्यासः नास्ति चेत् समाधानं न कर्तुं शक्यते। तस्यापत्यम् इत्यत्र षष्ठ्यन्तस्य कृतसन्धिकार्यस्य परिनिष्ठितस्य इत्यस्य अर्थः किम् अस्ति? कृतसन्धिकार्यस्य परिनिष्ठितत्वं तदा एव भविष्यति यत् संध्यादि सर्वं कार्यं कृतम् अस्ति तदनन्तरमेव तद्धितस्य उत्पत्तिर्भविष्यति। अतएव सर्वं कृत्वा वीक्षाणाम् एकशेषाधिकं कृत्वा अनन्तरं तद्धितस्य अणप्रत्ययस्य प्रवृत्तिर्भवति। अस्ति न वा? अतः एकशेषाधिकं यत्किमपि त्वया कर्तव्यम् अस्ति तद्धितात् प्रागेव त्वया कर्तव्यम् अस्ति। तदेव लिखितम् अस्ति समर्थ समर्थ ग्रहणेन समर्थ पदविधि एकम् अस्ति। अत्र न तस्यापत्यम् इत्यादि स्वपि समर्थ इत्यस्य अनुवृत्तिरागच्छति। तेन च समर्थ इत्यनेन समर्थ इत्यस्य परिनिष्ठितत्वम् अपरिनिष्ठितत्वम् इत्यस्य कः अर्थः? कृत्सन्धिकार्यत्वम् इति परिनिष्ठित प्रातिपदिकात् तद्धितोत्पत्तेः। परिनिष्ठित प्रातिपदिकात् प्रातिपदिकमपि लिखितं परिनिष्ठितमपि लिखितं परञ्च परिनिष्ठितं तावत् न स्यात् यावत् संध्यादिकं न कृतं स्यादिति। तद्धितोत्पत्तेः पूर्वम् एकशेषे पश्चात् तद्धिति वाच्यं। तेन किं भविष्यति? पूर्वम् एकशेषः भविष्यति तत्पश्चात् एव तद्धित् प्रत्यय। अतः भिक्षा भिक्षा इत्यादि स्थलेषु पूर्वम् एकशेषः भविष्यति। एकशेषे जाते पुनश्च भिक्षा आम् भवति तेन भिक्षा अणाम् भवति। पुनश्च तदनन्तरं समूहे अर्थे अणप्रत्ययः क्रियते इति। प्रातिपदिकाधिकारात् किं तत्सामर्थ्यं कृतवर्णानुपूर्विकत्वम् भाष्यात् प्रातिपदिक संबंधी वर्ण मात्रा से श्रेय तत्संबंधी वर्ण निमित्त कार्येन परिनिष्ठितत्वस्यैव आश्रय इति। इदं सामर्थ्यम् इत्यस्य अभिप्रायः दातुं केवलं प्रातिपदिकमेव न अपितु संध्यादिकं यत् कार्यं संधि प्रवृत्ति यत् कार्यं कृतम् अस्ति तेन परिनिष्ठितं यदा जातं तदनन्तरमेव तद्धितस्य उत्पत्तिर्भविष्यति इति अभिप्रायः अस्ति। तो केवलम् आनुपूर्वी वर्णदर्शनेनैव परिनिष्ठितत्वं नागमिष्यति विभक्ते। ओहो एतदपि पूर्वम् आगतमस्ति। अतः संध्यादि कार्यं कृते सति अपि एतेन इदानीं निष्कर्षः जातः पूर्वम् एकशेषादि कार्यम् अस्माभिः कर्तव्यं तदनन्तरमेव तद्धितस्य उत्पत्तिर्भविष्यति। अतः भिक्षा च भिक्षा च भिक्षा च इति बहुवचनं कृत्वा षष्ठ्यां विभक्तौ आम् विभक्तिरानीय एव इदानीं च समाना विभक्ति अस्ति। एकशेषः क्रियते भिक्षा आम् पुनश्च तदनन्तरं तत् समूह अर्थे अण प्रत्यय क्रियते तेन तद्धित तद्धिते स्वच्छामादे इति सूत्रेण आदिवृद्धि तेन भैक्ष भसंज्ञा व्यसेत च इति सूत्रेण अकार लोप तेन भैक्ष इति। अत्र सामान्ये नपुंसकम् इति सूत्रेण नपुंसकता आगमिष्यति तेन नपुंसके सोरमि पूर्व रूपे कृते भैक्षम् इति रूपं भवितुम् अर्हति इति। इदानीं मूलेपि दिक् इत्यन्तं यावत् आगतम् अस्ति। पुनः अग्रे चर्चा अस्माभिः करिष्यते। तद् क्व अग्रे लिखितम् अस्ति अग्रे उत्तरं दत्तम् अस्ति प्रातिपदिकाधिकारात् किं तत् सामर्थ्यं। तो प्रातिपदिकस्य अधिकारः अस्ति तत् केवलं शुद्धं प्रातिपदिकम्। अग्रे कृतवर्णानुपूर्वकम् इति भाष्यात् प्रातिपदिक संबंधी वर्ण मात्राश्रय तत्संबंधी वर्ण निमित्त कार्येन परिनिष्ठितस्यैवान्वयः।
केवलं प्रातिपदिकं न केवलं वर्णान् पूर्वी वर्ण अपितु तत्सम्बन्धी यत् किमपि कार्यं कर्तव्यं प्रातिपदिक सम्बन्धी यत् किमपि संध्यादिकं कार्यं कर्तव्यम् अस्ति तत्सर्वं कार्यं तदेव परिनिष्ठितं भवति। इदानीं जिज्ञासा कृतं प्रातिपदिकम् इत्यनेन केवलं वर्णसमुदाये इति न परिनिष्ठितं इत्यस्य कृत्सन्धिकार्यं यद् उक्तम् अस्ति तद् ग्राह्यम्। अतः भिक्षा आम यदा जातं तदा एव अण् प्रत्ययः कर्तुं शक्यते। अभिप्रायः अस्ति एकशेषाधिकं यदा भवति तदनन्तरं तद्धित् प्रत्ययस्य उत्पत्तिः भवितुम् अर्हति। अतः विकल्पः दत्तः केवल प्रातिपदिकं न परिनिष्ठितं केवल अण्पूर्वी वर्ण इत्यपि न परिनिष्ठितं तत्सम्बन्धी विभक्त्यादिकं यत् कार्यं कर्तव्यं संध्यादिकं यत् कार्यं कर्तव्यं तत्सर्वं कृतं चेत् तदेव परिनिष्ठितम् आगमिष्यति। पूर्वं तु वाच्यं दत्तमस्ति तस्य समाधानं नास्ति एतदेव नास्ति अपि तु सर्वं कृतम् अस्ति तदेव परिनिष्ठितत्वं तत्र आगच्छति। तत्रैव साधुत्वम् अस्ति तत्रैव धर्मः अस्माभिः अनुमीयते। अस्तु इदानीं भवतां